भवति इति कारणाय ऐ थिङ्क्। अस्तु, वयं प्रारम्भं कुर्मः। स्वागतम्। परह्यः अस्माभिः द्वितीया विभक्ति अन्यत् आरभ्य यदि तर्हि विषये वदन्तु। मीनाक्षी, यदि तर्हि अद्य वर्षा न अभवत्, बहवः कक्षार्थम् आगच्छन्ति। If there was no rain, many would have come. न अभवत्, यदि इदानीं वर्षा न अभवत् तर्हि बहवः कक्षाम् आगच्छन्ति। यदि तर्हि अस्तु भानु, यदि तर्हि यदि वाहने वाहने नास्ति, बहूनि वाहनानि न सन्ति, तर्हि नगरं सुन्दरं भवति, शुद्धता भवति, सुन्दरं नगरं सुन्दरं भवति। भवतु। यदि तर्हि वयं शुद्धि वातावरणं शुद्धि करोति, वयं कुर्मः, वयम् इत्युक्ते कुर्मः, तर्हि the whole world will be समग्रं विश्वं सुन्दरं समग्रं विश्वं सुन्दरं भवति, तादृशं भवतु। तर्हि बृहत् भारतीय संस्कृतं न भवति। यदि संस्कृत भाषा न भवति, तस्य भाषणं न भवति तर्हि बृहत् भारतीय संस्कृतिं न भवन्ति। तस्य भाषणम् इत्युक्ते तस्य न उपयोगः। न यदि तर्हि बृहत् भारतीय संस्कृत the culture of India won't have existed, न भवन्ति। न संस्कृति न भवति, यदि संस्कृतं नास्ति संस्कृति न भवति, तद् वक्तुम् उच्यते। भाषा न भवति, संस्कृति अपि नष्टं भवति, तर्हि बृहत् भारतीय संस्कृति न भवति अपि भवति च। सः किं वदति तत् उत्तमं। सः वदति यदि संस्कृतभाषा न भवति तर्हि भारतदेशे संस्कृतिः अपि न भवति इति। उत्तमं। तत् कंटेनर कंटेंट इति मया प्रथमदिने उक्तं, तस्य यदि तर्हि उपयुज्य विशेषतया सः उक्तवन्तः। गोविन्दराज महोदय, यदि तर्हि दुर्योधनः युधिष्ठिराय राज्यं ददाति, युद्धं न भवति। दत्तवान्। Let us talk in past tense only. यदि दुर्योधनः युधिष्ठिराय राज्यं दत्तवान् आसीत् इति वक्तव्यं, तर्हि महाभारतस्य न आसीत् एवं वक्तुं भवतु। यदि तर्हि वयं धर्मं रक्षामः, धर्मो रक्षति रक्षितः। उत्तमं वाक्यं तत्। यदि तर्हि उपयुज्य मनुस्मृत्यां यत् अस्ति तस्य अन्यतया उक्तवती सा। यदि वयं धर्मस्य रक्षां कुर्मः, धर्मम् अस्माकं रक्षणं करोति इति। यदि तर्हि वदतु। यदि तर्हि अलङ्कृत अक्षरा वदतु। यदि तर्हि यदि गृहपाठं नास्ति अहं निश्चयेन आगमिष्यामि, नैव अन्यत् किमपि वदतु। सुलभं वाक्यं वदतु। यदि तर्हि
प्रयत्नं करोतु, चिन्ता न। मध्ये यत् संस्कृतपदं न जानाति आङ्ग्लपदम् उपयोजयतु, वयं तस्य निवारणं कुर्मः, चिन्ता मास्तु। प्रयत्नमेव करणीयम् अस्माभिः। वदतु यदि अन्यः कोऽपि मिहिरः यदि तर्हि चलचित्रे नास्ति तर्हि अहं चलचित्रं न पश्यामि। ओ उत्तमवाक्यं। यदि रजनीकान्तः कपाली चलचित्रे नास्ति अहं तत् चलचित्रं न पश्यामि एव। उत्तमं। नूतन चलचित्रस्य विषयः तत्तु यद्यपि तथापि यद्यपि अहं तमिळ् न जानामि तथापि रजनीकान्तस्य चलचित्रं पश्यामि एव। गिरीश, यदि वयं संस्कृत भाषा अभ्यासं न कुर्मः उत्तमं, शुद्धं, तर्हि संस्कृतं सुलभं न भवति। उत्तमं। संस्कृतं सुलभं न भवति। यदि वयं संस्कृतस्य अभ्यासं न कुर्मः तर्हि संस्कृतं सुलभं न भवति। यदि वर्षाकाले वर्षा नास्ति तर्हि कर्षके बहु विचारः, जनान् बहु कष्टम् अनुभवन्ति, सर्वे प्राणिः अपि बहु कष्टम् अनुभवन्ति। एवं किमपि यदि तर्हि विषये यदि अहं प्रातःकाले शीघ्रम् उत्तिष्ठामि न उत्तिष्ठामि सन्ध्यावन्दनं सन्धि गच्छति। न आनीतवान्, उत्तमं। यदि हनुमान् सञ्जीवनं न आनीतवान् लक्ष्मणस्य उज्जीवनं न अभवत् स्यात्, न अभवत्। उत्तमं वाक्यं। जार्ज किमपि यदि तर्हि विषये अस्तु भवतु। किञ्चित् अग्रे गच्छामः वयं। प्लीस्। यदि प्रतिदिनं नियतः योगासनं करोति तर्हि आरोग्यं बुद्धिः वर्धते। तत् परस्मैपदी वर्धन्ते वर्धते इति। उत्तमम्। यदि सर्वं भगवत्प्रसाद चिन्तयन्तु, सर्वे सर्वस्य बहुवचनं सर्वे भगवत्प्रसाद चिन्तयन्तु तर्हि लाभनष्ट न प्रभवति। लाभ नष्टस्य विषये अधिक इस् गेटिङ्ग् सम्वेर्। किञ्चित् तस्य निवारणीयं भवतु भवतु। उत्तमः प्रयोगः, अभ्यासः एव। यदि भवान् कार्यं न करोषि तर्हि कार्यालयम् असफलता भवति। भवान् करोषि न, त्वम् एव करोषि। भवान् इत्युक्ते करोति एव, तदर्थमेव वयं भवान् उपयोगं कुर्मः। संस्कृतभाषायां भवान् भवति इति यदि वयं प्रयोगं कुर्मः तत् मध्यमपुरुषं न, सेकेण्ड् पर्सन् न, तत् प्रथमपुरुषः विच् इस् थर्ड् पर्सन्। तदर्थमेव वयं भवान् भवति इति उपयुज्य त्वं पदस्य निष्कासितवन्तः। करोषि इति त्वं पदस्य भवति। अस्तु, किञ्चित् चित्रं दृष्ट्वा किञ्चित् प्रयत्नं कुर्मः, तत् सौन्दर्याय भवति। अस्माकम् इनोवेशन् इतोपि अधिकं भवति। वदतु प्राची, एकं वाक्यं वदतु तत्र यत्किमपि। एकनिमिषम्। पुरोहितः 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 पूजां करोति, समीचीनतया आरम्भं कृतवती। वयम् अग्रे गच्छामः, भवती वदतु। बहूनि नारिकेलफलानि सन्ति। नालिकेराः फलानि च, बहवः नालिकेराः, बहूनि फलानि च।
सन्ति सन्ति हाँ सर्वे जनाः फोटो वदतु चित्रग्रहणार्थं पश्यन्तः सन्ति all are looking at for the photo सर्वे गणपति देवानां पूजां कुर्वन्ति सर्वे इति कारणेन कुर्वन्ति नाना पात्राणि विविधानि भक्ष्यान्न अस्ति विविधानि भक्षणानि सन्ति भक्षणानि सन्ति प्रसादाः सन्ति प्रसादः इति पुल्लिङ्गः तस्मात् प्रसादाः सन्ति तत्र चित्रः चित्रं नारिकेलः अतीव सन्ति तस्मिन् चित्रे in that picture tatra chitram means that picture you are saying in that picture saptami vibhakti tasmin chitre nalikeraah bahavaha santi गणेशस्य देवालयः अस्ति एतत् बहुशः गणेशस्य देवालयः अस्ति भवतु भिन्न भिन्न विषयाः सन्ति तत्र कृपया उच्यन्तु वदतु भोः नालिकेरकण्डवन्दनं सन्ति तद् वारं वारं सर्वे वदन्ति ऐ थिङ्क् यु आर् आल् वेरि अट्राक्टेड् बै द कोकोनट् अन्यत् किमपि वदन्तु शिवमले किमपि वदन्तु न 48 अधिक 8 इति अहं मन्ये तस्य पुरोहितस्य पृष्ठतः समयसूचिका अस्ति पुरोहितः पृष्ठतः समयसूचिका अस्ति तत् 8 अधिक 40 इति सः वदति उत्तमम् अस्मिन् चित्रे पूजाविषये अपेक्षा भोग्यविषये अपेक्षया compared to the puja the eating items are more तदेव सः वदति तत्र समयसूचिकायाः उपरि किम् अस्ति समयसूचिकायाः उपरि किम् अस्ति गणपति इति अहं मन्ये कमपि देवस्य इति वक्तव्यम् I think it looks like Ganapati. We don't know. चित्रस्य दक्षिण भागे किम् अस्ति एतत् सर्वं प्रयोगं कुर्वन्तु वामभाग दक्षिणभागे एतत् सर्वं वयं कृतवन्तः दक्षिणभागे विद्युत् दण्डदीपः दण्ड स्टिक् दण्डदीपः ट्यूब् लैट् चित्रस्य दक्षिणभागे दण्डदीपः अस्ति अनन्तरं वदन्तु भिन्न भिन्न विषयाः सन्ति यत्र कुत्र ओ फ्लोर् भवतु कृष्ण अथवा श्वेत टैल्स् भवतु तैल अहं तैलम् इति चिन्तितवान् भवतु चिन्ता न उत्तमं मणिप्रवालः करणीयम् अस्माभिः तस्मिन् चित्रे पात्रे प्रसादम् अस्ति तस्मिन् चित्रे पात्रे प्रसादम् अस्ति तस्मिन् देवालयम् अति सुन्दरम् अस्ति यदि अहम् एतं देवालये गमिष्यामि तर्हि सन्तोषम् अति सन्तोषम् ओ उत्तमं वाक्यद्वयम् अटैच् कृत्वा एकं दीर्घं कृतवती महोदय श्री वदति एतत् उत्तमम् अस्ति तस्मात् यदि अहम् एतत् देवालयं गमिष्यामि तर्हि बहु आनन्दम् अनुभविष्यामि इति वदति उत्तमम् एकनिमिषम् तस्मिन् चित्रे गणेशदेवस्य अलङ्कारः सम्यक् अस्ति
कम्बलस्य उपरि तिष्ठवन्तः तिष्ठवन्तः they are there. Stand is standing. Uttishta means get up. Uttishta means get up. Tishta is being in that position like that. Sridhara ekanimisam. तस्मिन् चित्रे पुरुषः किं युतवं न धारयतु न धारय किं विना किमर्थम् इति वक्तुम् अद्य एतस्य प्रयोगं वयं करिष्यामि किमर्थम् इति किमर्थं युतकं न धारयन्ति इति तत् केरळदेशे स्यात् अथवा मङ्गलूरुप्रदेशे स्यात् तत्र अस्माभिः निष्कासनीयम् अस्ति तस्मात् भवान् वदतु तस्मिन् चित्रे प्रकोष्ठे उपरि त्रीणि घण्टाः सन्ति त्रीणि घण्टा 1 2 3 उत्तमं गुड् अब्सर्वेशन् अस्ति भवती वदतु तत्र इन्वेंटरी कृतवती कति पुरुषाः कति बालकाः कति महिलाः इति इन्वेंटरी समापितवती सा माता एकनिमिषम् तस्मिन् चित्रे गणपत्यां मण्डपं बहु सुन्दरं मण्डपः मण्डपम् इति कर्मप्रयोग द्वितीय विभक्ति करणीयं चेत् इट् शुड् बि अटैच्ड बिट्वीन् अ कर्ता एंड द क्रियापद मण्डपः स्वतन्त्रतया वक्तव्यं मण्डपः पुरतः एकं न एकं बृहत् दीपं न दीपः अस्ति न दीपं न दीपं इत्युक्ते द्वितीय विभक्ति दीपं प्रज्वालयामि इति वक्तुं शक्नुमः दीपः अस्ति प्रसादस्य दृश्यते गणेशदेवस्य निश्चयम् आनन्दम् अनुभवति सर्वं दृष्ट्वा अद्य एतस्य वयं प्रयोगं कुर्मः तत् एतावत् न कृतवान् अद्य वयं कुर्मः हैविंग सीन इट अनन्तरम् एकनिमिषम् यदि अहम् अद्य तत्र गच्छामि तर्हि अहं प्रसादं प्रापयिष्यामि प्राप्नोमि यदि सा वदति यदि अहं तद् देवालयम् अद्य गच्छामि तर्हि प्रसादः प्राप्नोमि अपि भवति यः कोऽपि तद् एकः अपि उक्तवान् भवतु दीपः अस्ति दीपः अस्ति अस्तु अग्रे गच्छामः सर्वे जनाः गणपत्यां न पश्यन्ति प्रसादविषये अथवा चलच्चित्रस्य विषये तेषाम् अभिरुचिः अत्यधिका अस्ति वस्त्रं धारयति सर्वे जनाः गणपतिं न पश्यन्ति अन्यत्र पश्यन्ति सत्यं तदेव अस्तु अन्तिमम् अनन्तरम् अग्रे गच्छामः तस्मिन् चित्रे कालयन्द्र काले 40+9 प्रदर्शयति उत्तमम् अग्रे गच्छामः किञ्चित् यदि तर्हि अभवत् अस्माभिः पुनरेकवारं न आरभ्य पर्यन्तं किञ्चित् वदन्तु आरभ्य पर्यन्तं अस्मिन् मासे दिनाङ्कः आरभ्य पर्यन्तं ओह उत्तमं पश्यन्तु वाक्यम् अस्मिन् मासे लुक् एट् द वाक्य निर्माणं कथं करोति इति अस्मिन् मासे 11 दिनाङ्कः आरभ्य किमपि उक्तवान् 27 पर्यन्तम् उक्तवान् वा 27 पर्यन्तं मम मातामह्याः गृहं गमिष्यामि फ्यूचर आई विल गो अद्य 7 दिनमेव सः 7 दिनाङ्क आरभ्य 12 दिनाङ्कपर्यन्तं किं भविष्यति इति वदति अहं 6 वाक्यानि वदन्तु इति उक्तवान् तस्मिन् विषये वदन् अस्ति सः इदानीम् उत्तमवाक्यं फ्रॉम 11th to 14 27 किमपि
अग्रिमकालस्य भविष्यत्काले प्रयोगं करोति. आरभ्य पर्यन्तम्. आगमवारे आगामि आगामिवारे आगामिवारे सोमवारतः आरभ्य सोमवासर सोमवार उभौपि सोमवार आरभ्य पर्यन्तं मम कार्यालये ग्राहकः आगच्छति. दीर्घम् उत्तमं वाक्यं. सब्स्क्रैबर्स् किं वदति? कस्टमर्स्. सब्स्क्रैबर्स् कस्टमर्स् किमपि भवतु. कार्तिक् तः पर्यन्तम् अथवा आरभ्य पर्यन्तं किमपि वदतु. फ्रम् टु प्रयत्नं करोतु. फ्रम् टु आरभ्य पर्यन्तं तत् अत्र अस्ति. अन्यत् किमपि वदतु. पर्यन्तं उत्तमं वाक्यं. गृहम् आरभ्य क्लास् रूम् पर्यन्तम् अहं गच्छामि. भवतु. द्वादशवादनतः त्रिवादनं पर्यन्तम् अहं चलच्चित्रं दृष्टवान्. प्रतिदिनं सायङ्काले 7 आरभ्य रात्रौ 10 पर्यन्तं दूरदर्शनपेटिकायां दीर्घनाटकां पश्यामः वयं. टेलिसीरियल्, मेगा सीरियल्. यदि श्वः गृहम् आगमिष्यति. सत्यम्, आगमिष्यति एव. सत्यं, श्वः इति कारणेन आगमिष्यति एव भवति. सत्यम्. अस्तु, इदानीं पञ्चमी विभक्तिं पश्यामः. 5th पञ्चमी विभक्ति अपादानः इति वदन्ति. फ्रम् टु इस् पञ्चमी विभक्ति. फ्रम्, औट् आफ्, सेपरेशन्. यत्किमपि विभज्य वक्तव्यं, यत्किमपि वस्तुं विभज्य वक्तव्यं. फ्रम् काश्मीर् इति यदि वयं वदामः, वि वाण्ट् टु गेट् औट् आफ् काश्मीर्. औट् आफ्, फ्रम् इति वक्तव्यं. तः इति प्रयोगं कर्तुं शक्नुमः पञ्चमी विभक्ति. तः न चेत् विद्यालयः इत्युक्ते विद्यालयात्, आत् इति भवति. पुत्रः इदानीमेव विद्यालयात् आगतवान्. So he has left the school and come here. Apadana, that's why it's called apadana. You have to separate. Whenever you want to separate and talk. Vrikshat palaha padati, patati. Means the fruit is detaching from the tree. And it falls. Urva rukamiva bandhanat mrityor mukshiya. Bandhanat mukshiya. Take me out of bandhana. Urva rukamiva. Mahamrityunjaya mantra is like that. Urvarukamiva bandhanat mrityor mukshiya ma amritat. Not from immortality. Ma amritat. Ma is mastu. Don't. From where? Amritat. Immortality. From immortality. Panchami vibhakti. Ma amritat. Mrityor mukshiya. Ma amritat. That's what the Mahamrityunjaya mantra says. Mritat. Bandhanat. Now only. Idanim aham tasya prayogam na kritavan. Idanim samayasya vishayah. Idanim means now. Tadanim means at that time. Kadanim means when. Kakara agachati chet prashnah bhavati. Kadanim agachati. Kadanim is a little bit specific time. Tadrishasya yadi I am kinchit detailed closer. Kadanim itukte at what time. When is different from at what time. Kadanim itukte at what time. Tateva. Idanim means at this time. Idamidanim eva means just now. Idamidanim eva. They are emphasizing the coming at this point in time. So idanim, tadanim, kadanim. This is again another pattern. Idanim, tadanim, kadanim. Aham tasya prayogam na kritvan parantu vayam kartum shaknumah. Idanim is now, at this point in time. Tadanim means at that point. Tadanim aham tatra asam. You are narrating something. At that time, say, at that time I was there. At that time, at this time. Tada kada is generally the
that time is different from this that time. This is very narrative. किंच कदानीम इस प्रश्न है ना, ककारस्य प्रश्न है होती at what time, कदानीम आगच्छति, कदा आगच्छति, कदानीम आगच्छति. कदानीम makes it a little more specific. न इतः ततः दूरे वदम सः ये अहं तद् गुरुगांव मध्ये आसं किमपि. Anyway, we'll come back. पुत्रः इदानीमेव विद्यालयात् आगतवान्. अहं चेन्नै नगरात् श्वः आगमिष्यामि. श्वः आगमिष्यामि. श्वः आगमिष्यामि. ह्यः न, ह्यः इत्युक्ते आगतवान्. श्वः आगमिष्यामि चेन्नै नगरात्. I will come from Chennai tomorrow. तदेव अहं वक्तुम् इच्छामि. चेन्नै नगरात् आगमिष्यामि. Future and past we use for from when we want to show that to operationalize that is yat only. तत् क्रियापदे पास्ट एंड फ्यूचर क्रियापदे एव भेदः भवति, अन्यत्र भेदः न भवति. किमर्थं चेत् तस्य उद्देशः अन्यः. कालस्य उद्देशः क्रियापदे एव अस्ति. कालस्य उद्देशः अन्यत्र यत्र कुत्रापि नास्ति. ह्यः गतवान्, श्वः गतवान् न भविष्यति. श्वः इस् फ्यूचर, टुमारो. सो गमिष्यति, गमिष्यामि, आगमिष्यामि. यत्किमपि क्रियापदस्य उपयोगं करणीयं भविष्यत् काले. अस्तु. गुरोः ज्ञानं सम्पादयतु. उकारान्त शब्दः गुरुः, गुरु शब्दः. So far it is, the first example is akaranta. प्रथमः उदाहरणम् अकारान्त. अकारान्तस्य आत् भवति. रामः रामात्, बालः बालात्, विद्यालयः विद्यालयात्. एतत्तु नपुंसकं, नपुंसकस्य पुल्लिङ्गवत्. नगरं नगरात्, पुल्लिङ्गवत्. From the third case onwards, pullinga and napumsakalinga are same. Therefore, nagaram is a napumsakalinga. Pustakat, udyanat. Mata pitara udyanam walking gatavantah. Udyanat kada agachati. Evam what time they are coming back. Sarvam napumsakalingasya. Ukarantah, guru, guruhu, ukarantah. Guru, guroho. अत्र पश्यन्तु भवति तत् चिटिकायां वा पुस्तके वा भवति अन्तिमे. अत्र नास्ति चेत् पुस्तके भवति, यत्र कुत्रापि भविष्यति. गुरोः, फ्रॉम द गुरु ज्ञानं सम्पादयतु. सो फ्रॉम द गुरु obtain knowledge. गुरोः ज्ञानं सम्पादयतु. उकारान्तः, उकारान्तस्य ओः भवति, एंडिंग ओः इति भवति उकारान्तस्य. गुरु इति उकारान्तः, एंडिंग विथ उ. सो फिफ्थ केस विल बी ओ, गुरोः. बहुवचनम्. एतावत् पर्यन्तम् एकवचनम्, एतत् बहुवचनम्. रामः रामेभ्यः, नगरः नगरेभ्यः. बहुवचनस्य गुरुभ्यः सर्वं तत्र भ्यः भ्यः इति भवति. बहुवचनस्य प्रयोगः. भिन्न भिन्न नगरेभ्यः महिलाः अत्र आगतवत्यः. महिलाः इति कारणेन आगतवत्यः. एकवचनं चेत् आगवती, आगतवती, आगतवत्यः. कान्फरेन्स् यत्किमपि अस्ति इति चिन्तयन्तु. तत्र भिन्न भिन्न नगरेभ्यः महिलाः सम्मेलनार्थम् आगतवत्यः. बहवः, लॉट ऑफ पीपल केम. बहुवचनं. सर्वेभ्यः जनेभ्यः धनं स्वीकुर्वन्तु. टेक मनी फ्रॉम एवरीवन. सर्वेभ्यः जनेभ्यः धनं. So I am also instructing in the plural. Maybe there are volunteers giving instruction. Dasha volunteers santi. Vayam instruction dadamah. Sarvebhyah janebhyah swikurvantu dev swikaroti na swikurvantu. Some collection has to be done, something chintayet. Evam. Udaharanam vadantu pullinge पंचमी विभक्त्यां. सर्वेभ्यः जनेभ्यः देवालयस्य पूजां कुर्वन्तु धनं स्वीकृतवान्. पूजार्थं
धनं स्वीकृतवान् कृतवन्तु डिपेण्डिङ्ग् अपान् सिङ्गुलर् प्लूरल् हा यदि वृक्षात् फलं न पतति तर्हि न्यूटने गुरुत्वाकर्षणः न आविष्करति वण्डर्फुल् यदि तर्हि उपयुज्य पञ्चमी अपि उपयोगं कृतवान् इफ् द फ्रूट् हेड् नाट् फालन् न्यूटन् वुड् नाट् हव् डिस्कवर्ड् ग्राविटी उत्तमवाक्यं यदि वृक्षात् फलः न अपतत् तर्हि न्यूटनस्य ग्राविटेशन् विषये अधिकं किमपि न दृष्टवान् स्यात् यु वुड् हव् फौण्ड् नथिङ्ग् तदेव वक्तुम् इच्छति किल उत्तमं वाक्यं यदि तर्हि एतस्य उपयोगं कृतवन्तः वदन्तु साहिती किमपि वदतु पञ्चमी विभक्ति फ्रम् somebody फ्रम् स्कूल् फ्रम् हास्पिटल् फ्रम् थियेटर् फ्रम् शाप् पाठशालात् पाठशालायां भवति विद्यालयः इति उपयोगं करोतु स्त्रीलिङ्गस्य इदापि न कृतवान् विद्यालयः इति चिन्तयतु मम विद्यालयात् अहं प्रतिदिनं बस् याने किं वक्तुम् इच्छति अहम् आगतवती सन् इति वक्तव्यम् आगतवती इति वदतु कृष्णात् परं तत्त्वं पञ्चविभक्ति विहाय इति अर्थं तत्र कृष्णात् परं तत्त्वं नास्ति इति तादृशमेव किल अहं न जाने कृष्णात् पञ्चविभक्ति नो कृष्णापरं कृष्णात् परं कृष्णात् परं तत्र विहाय इति अस्मिन् अर्थे भवति कृष्णं विहाय तदपि पञ्चम्यं भवति कृष्णं विहाय अन्यत् किमपि न जानामि इति लिविङ्ग् औट् कृष्ण ऐ डोण्ट् नो एनिथिङ्ग् तादृशस्य अर्थः तत् सर्वेभ्यः जनेभ्यः विद्या पठिष्यन्तु No, that means you are from all people. From all. Girisha. मातुः बुद्धिम् अथवा सत्कारं सम्पादयतु भवतु युवाङ् च्वाङ् तत् कथम् आसीत् किल चीनदेशात् आगतवान् उत्तमम् भजगोविन्दस्य व्याख्यानं पश्यन्तु सत्सङ्गात् निस्सङ्गं भवति निस्सङ्गात् निर्मोहं भवति निश्चलतत्त्वं भवति भजगोविन्दस्य व्याख्यानं करोति उत्तमम् अनन्तरं आगतवती उत्तमं गृहात् अत्र आगतवती अहं पक्षी सह उत्पतति द्विनराभ्यां समासे वक्तव्यं द्वाभ्यां नराभ्याम् इति वक्तव्यं भवतु पक्षी सह उत्पततः both fell along with the bird. That's what you are saying, na? भवतु अध्यापकः दिल्लीनगरात् आगतवान् दिल्लीनगरात् आगतवान् उच्यते भोः परित्यक्तवान् गौतमबुद्धः गृहं परित्यक्तवान् गृहं परित्यक्तवान् गृहात् गत्वा अन्यत् बुद्धः अभवत् कपिलवस्तु प्रदेशस्य युवराजः ततः गत्वा बुद्धः अभवत् अनन्तरं गृहं परित्यक्तवान् न गृहात् अन्यथा वक्तव्यं रामकृष्ण परमहंस गुरोः विवेकानन्दः ज्ञानं सम्पादितवान् भवतु स्त्रीलिङ्गप्रयोगः किञ्चित् अन्यथा भवति संपूर्ण ज्ञान
वेदत्वे आगतवन्तः इत्युक्ते कः अर्थः? फ्रॉम वेद, वेदात् नॉट वेदत्वे, भवतु वेदेभ्यः इति वदति वा? भवतु वेदत्वे आगतवन्तः भवतु भवतु स्त्रीलिङ्गस्य एवं भवति। लक्ष्म्याः पुस्तकम् आनयतु, ब्रिङ्ग्। नयतु इस् टेक्, आनयतु इस् ब्रिङ्ग्। फ्रम् लक्ष्मी ब्रिङ्ग् द बुक्। पञ्चमी, एतत् पञ्चमी किल? If I say Rajeshat pustakam anetu, take the book from you. From you bring. From Lakshmi, bring the book. I'm telling somebody else. Lakshmyaha pustakam anetu anyah api artha asti. Bring her book also. Tatapi sashti api Lakshmyaha eva. Ubopi tatra Lakshmyaha eva. Tasmat tadrishamapi vaktum shaknumaha. Plural like chatra. How do I use Panchami? Chatrebhyah, Nagarebhyah, जनेभ्य छात्र है अकारांत है, तस्मात् अकारान्ते एभ्यः भवति। नो स्त्रीलिंगस्य किंचित अन्यथा पश्यामः। पाठशालायाः सर्वे छात्राः कुत्र गच्छन्ति? छात्राः कुत्र गच्छन्ति? वेर आर द स्टूडेंट्स गोइंग फ्रॉम द स्कूल? कुत्रापि एक्स्कर्षन् गतवन्तः स्यात्, तस्मिन् विषये भवतु, अथवा सायङ्काले कुत्र गच्छन्ति इति अपि प्रश्नः भवति। आपणः, मया असमीचीनम् उक्तम्। आपणः अकारान्त स्त्री पुल्लिङ्गः एव। आपणात् शाटिकाम् आनीतवती। अहम् आपणात् शाटिकाम् आनीतवती। सारी शाटिकाम् आनीतवती। नगरात् उत्सवसमये रङ्गवल्ली रचयन्ति। रङ्गवल्ली तत् भवतु। सर्वे महिलाः नगरात् उत्सवसमये अन्यथा वदतु, यत् समीचीनं न। सर्वे महिलाः उत्सवसमये नगरात् ग्रामम् आगच्छन्ति इति वदतु। इट् इस् नाट् तत्र नगरस्य महिलाः रङ्गोली कुर्वन्ति इति वक्तव्यं। नगरात् इति तत्र न भवति। नगरात् परन्तु ग्रामम् आगच्छन्ति उत्सवार्थम् इति वक्तुं शक्नुमः। उत्सवसमये सर्वे महिलाः नगरात् ग्रामम् आगच्छन्ति, तत् वक्तुं किञ्चित् परिवर्त्य वयं शुद्धीकुर्मः। नगरात् ग्रामम् आगच्छन्ति उत्सवार्थम्। पश्यतु, पुल्लिङ्गे एभ्यः इति भवति, स्त्रीलिङ्गे आभ्यः इति भवति। तथैव आभ्यः इति भवति। पाठशालाभ्यः, तत्र एभ्यः, नगरेभ्यः, विद्यालयेभ्यः, पाठशालाभ्यः, आभ्यः। This is a very standard pattern for most of the endings. आभ्यः आभ्यः, एभ्यः एभ्यः, एवं भवति। आभ्याम् आभ्याम्, महिलाभ्यः, तत्तु द्विवचनं भवतु। तत्तु द्विवचनं, द्विवचनं। पाठशालाभ्यः वदन्तु भोः किमपि। पाठशालायाः सर्वे छात्राः पुल्लिङ्गं, पाठशालाभ्यः बालिकाः स्त्रीलिङ्गं। यूसेज् लैक् पाठशाला स्त्रीलिङ्गं, पाठशाला स्त्रीलिङ्गं, बट् छात्रा इस् पुल्लिङ्गं, सो पाठशालायाः। एवं पश्यन्तु, गच्छन्ति क्रियापदं, कर्ता इस् दिस् फेलोस् आर् गोयिङ्ग्। एतयोः सम्बन्धः अस्ति, तत्र समाप्य। अन्य सर्वं तत्र वस्तु किं लिङ्गः भवति तत् उद्देश्य करणीयम्। अत्र छात्राः पास्ट् टेन्स् इति चिन्तयतु उदाहरणार्थम्। अत्र छात्राः इति सन्ति, छात्राः न पुरुषाः सन्ति। अत्र किं करणीयम् इत्युक्ते गतवन्तः इति वक्तव्यम्। महिलाः इति अस्ति चेत् गतवत्यः इति वक्तव्यं। सो कर्ता तथा क्रियापदस्य एव एतत् सम्बन्धः भवति। अस्य पदं पश्यतु,
तत् पुल्लिङ्गं वा स्त्रीलिङ्गं वा दृष्ट्वा तस्य विभक्तिं करोतु तावदेव तस्य एतयोः सम्बन्धः नास्ति इट इज ओनली एडिंग दैट्स व्हाई आई सेड मिनिमम सेंटेंस इज कर्ता क्रियापदम अस्मि इज इनफ अहम अस्मि इज इनफ अन्य सर्वं अटैचमेंट तादृशं करणीयम् इति दृष्ट्वा तत् उद्देश्य कुर्वन्तु तस्मात् तत्र पुल्लिङ्ग तत्र स्त्रीलिङ्ग इति संशयः मास्तु एतत् पृथक् बहुवचनम् एकनिमिषम् फ्रॉम द टैप वाटर इज नॉट कमिंग न प्रवहति भवान् किमपि पृष्टवान् ग्रीष्म ऋतु नगरवासी शीतल प्रदेशे गच्छन्ति नगरात् शीतल प्रदेशं गच्छन्ति ग्रीष्म ऋत्यां तस्मिन् समये नगरवासिनः नगरात् शीतल प्रदेशं गच्छन्ति वदतु प्राची उच्चैः वदतु सर्वेभिः न श्रूयते उच्चैः वदतु दण्डः पत्नाः हस्तः आरभ्य Is that right? Uncle, I mean the stick fell from his hand. I'm not getting what it is. दण्डः पत्नाः आरभ्य हस्तः इत्युक्ते Yes, sir. Tell it in English. What do you want to say? The stick fell from his hand. अस्तु दण्डः हस्तात् पतति दण्डः पतति अधः पतति इट फॉल्स डाउन दण्डः फ्रॉम द दण्ड इट फॉल्स दण्डः फ्रॉम द हैंड इट फॉल्स नो हस्तः अस्ति तस्य पंचमी उपयोगं करोतु हस्तम् इति हस्तात् पतति दण्डः हस्तात् पतति अयं पाठशालायां सर्वे छात्र प्रबन्धविषयं पठितवन्तः भवतु पाठशालाभ्यः न पाठशाला इति वक्तव्यम् अस्तु किञ्चित् वयं अभ्यासं कुर्मः किञ्चित् स्पष्टता भवेत् लक्ष्म्याः पुस्तकम् आनयति सेम् थिङ्ग् इफ् ऐ वाण्ट् टु से फ्रॉम अ मेल रामात् वयम् एतत् पश्यामः पेज् 109 9+100 अत्र पश्यन्तु बाक्स् त्रयम् अस्ति तत्र प्रथमपङ्क्त्यां एतत् कोऽपि वस्तु अथवा किमपि अस्ति द्वितीये तादृशम् अस्ति तृतीये क्रियापदम् अस्ति उपयुज्य वयं वदामः उदाहरणात् अश्वः ग्रामात् किं भवति आगच्छति इट् केम् फ्रॉम द हार्स केम् फ्रॉम द विलेज ग्रामात् आगच्छति वयम् अतः आरम्भं कुर्मः इतः वदतु द्वितीयं कङ्कणम् इत्युक्ते कः कङ्कणं न कङ्कणं हस्तात् पतति कङ्कणं हस्तात् पतति द बैंगल इज फॉलिंग फ्रॉम और आउट ऑफ द हैंड अनन्तरं हारः कण्ठः 109 कंटात the necklace is falling from the neck patati anantaram patati eva
पतति वृष्टि आकाशात् पतति तदपि आकाशात् आकाशात् पतितं तोयं यथा गच्छति सागरम् आकाशात् पतितं तोयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति इति वयं वदामः आकाशात् पतितं तोयं from the Aka you mentioned that Vrishti is rain Adivrishti Anavrishti vadanti kila either Adivrishti or Anavrishti too much of rain or no rain Varsha is not rain. Varsha is also Varshayati iti karanena Varsha mata Yatrikah Bhojanashalat Agachati Kechanaha Bhojanasalat patati tavat kadanti tasmat Bhojanasalat patati api Kechanaha Giryat Pravahati Pravahana irka Pravahati flowing gushing Bhojanashalayam correct Bhojanashalatna Bhojanashalayam Akaranta Strilinga Bhojanashalayam you are right Bhojanashalayah sorry Bhojanashalayah sorry since you said Wali Dronyat patati. Jalam dronyat patati. Droni ityukte bucket. Oh, droni is a strilingam. Tasmat dronyaha. Dronyaha. Strilinga. Ikaranta kila. Dronyaha. Bhavan vadat. No, Kashi eva asti nagarasya yojanam na korotu. said Pathashala that changed Pathashalaya from in one sentence and another sentence used Pathashalabhya because of the main actor. No, not the main actor. Tadeva sah prishtavan. Atra pashyantu. Ekanimsham. Tasyaha prashnam vayam kinchit nivarayamah. Avadatu kutra? Kutra shanka vartate? Bhavatu. That is one school. Chatla is the main. No, that is why I am vadami. Sahapi tasmishe nivaritvan. Etat karta kriyapadasya eva sambandha. Karta bahuvachane asti iti karanena kriyapadah api bahuvachane asti. Etat स्वतंत्रतया निर्णयं करोतु एक पाठशाला वा दश पाठशाला वा भवती एव निर्णयं करोतु. Don't mix these two. From one school or 10 school you decide. But if 10 students are coming, put R instead of yes. अवगतम्? कर्ता मत्ता क्रियापदस्य एव एतादृशस्य निर्णयः भवति. अन्यस्य यत् उद्देश्य वदति तत् वदतु. गिरेः करेक्ट गिरेः sorry गिरेः What's the meaning of pravahati? flows नदी न किमपि अस्ति किल गंगा वा नदी नदी गिरेः सत्यं तद् दृष्टवान् धेनुः धेनु शब्दस्य न पश्यन्तु मयापि सर्वं किञ्चित् न धेनोः अथवा धेन्वः उभौ अपि अस्ति धेनोः धेन्वाः उभौ अपि अस्ति उभौ अपि कर्तुं शक्नुमः. भवान् वदतु. तत् समाप्तं. वयं भक्तः अभवत् क्षीरम् अपि अभवत् प्रकाशः. एकनिमिषम्.
भानुवत् न भानौ बनो न पतति अपि वक्तुं शक्नुमः फाल्स् आल्सो यु केन् से प्रकाशः आगच्छति आगच्छति भवतु तैलं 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 देयर इज ऑयल टैंकर व्हिच इज लीकिंग तैलं आगच्छति न पतति अथवा प्रवहति डिपेंडिंग अपॉन व्हाट इज द साइज ऑफ द लीक यदि प्रायशः तैलं फ्रॉम द टैंकर न प्रवहति बट द क्रैक इज वेरी बिग इट मे बी प्रवहति आल्सो प्रवहति इज फ्लोइंग पतति इज फॉलिंग तस्मात् आगच्छति न तत् असमीचीनम् आगति न भवति नार्मली पतति यदा कदापि प्रवहति अपि इफ इट इज अ गवर्नमेंट लॉरी एंड वाटर सप्लाई बोर्ड इट विल बी प्रवहति न पतति तेषां तादृशस्य कल्पना एव नास्ति यत्किमपि भवतु तत् यद् भवति तद् भवति एव तस्मात् प्रवहति शिखरात् प्रवहति नदी शिखरात् प्रवहति अनन्तरं अत्र पश्यामः तत्सर्वं समाप्तं 110 वयं गच्छामः शिखरात् शिखरात् आगच्छति न तत्सर्वं समान भक्तः काशेः ईकारान्त न काशी काश्याः मया सर्वं किञ्चित् काश्याः काश्याः भवतु वयम् एतत् पश्यामः तत्र एकं चित्रमस्ति चित्रे एतत् यात्रिकः कुत्र प्रस्थानं कृत्वा कुत्र कुत्र गच्छति इति तत्र अस्ति वयं किञ्चित् पश्यामः एतस्य प्रथमतया गृहात् सः कुत्र गच्छति सो वील एरो कृत्वा वयं वदामः सर्वं पंचमी विभक्त्यां भवति यात्रिकः गृहात् हरिद्वारं गच्छति अनन्तरं किम् अभवत् वदतु यात्रिकः गृहात् हरिद्वारं गच्छति अनन्तरं किम् अभवत् यात्रिकः वेयर डिड ही गो फ्रॉम देयर दिस इज द ट्रैवलर गृहात् हरिद्वारं गच्छति अनन्तरं हरिद्वारात् हिमगिरिं गच्छन्ति हरिद्वारात् हिमगिरिं गच्छन्ति इस् सेकेंड स्टॉप इज एतत् सर्वं पश्यन्तु एतत् सर्वं द्वितीयविभक्ति वक्तव्यं किमर्थम् इत्युक्ते गच्छति इस् अ क्रिया which is connecting to the kriya, so all those must be in second case. So haridwaram grihat haridwaram gachati haridwarat himagirim gachati anantaram na himagiriyat na himagirehe kashim gachati himagirehe kashim gachati काश्याः मथुरायाः आकारान्त रामेश्वरं गच्छति रामेश्वरात् प्रतिगृहं गतवान् अथवा प्रतिगृहम् आगच्छति किमपि भवतु तत् एकत् सर्क्यूट् अस्ति तस्य सर्वं पञ्चम्यां विभक्त्याम् एव अस्ति फ्रम् टु इति कारणेन सर्वं पंचम्यां विभक्त्याम् अस्ति अतः पश्यन्तु पंचम तत्र दशवाक्यानि सन्ति दशवाक्यानि किं तत्र पूरणीयम् इति अन्तिमे एकं पङ्क्त्यां दशशब्दाः सन्ति किम् उचितम् इति दृष्ट्वा तत्र स्थापनीयमस्ति अस्माभिः दशवाक्यानि दशवाक्यानां किञ्चित् रिक्तम् अस्ति तस्य पूरणार्थम् अन्तिमे एकं पङ्क्त्यां दशशब्दाः सन्ति उचित शब्दान् स्वीकृत्य वयं तत्र स्थापयामः
तथैव अत्र किञ्चित् पञ्चम्याः भवति अत्रापि विदेशात् प्रथम वाक्यम् एवमस्ति विदेशात् फ्रम् फारिन् जनाः भारतदेशं प्रति आगच्छन्ति रिटर्निङ्ग् अनन्तरं पक्षिणः दूरात् सरोवरं प्रति गच्छन्ति फ्रम् लाङ्ग् डिस्टेन्स् दे आर् कमिङ्ग् टु द लेक् दूरात् सरोवरं प्रति गच्छन्ति अनन्तरं महान् वृक्षः उद्भवति बीजात् महान् वृक्षः उद्भवति बीजात् अनन्तरं तस्याः तस्याः वीत्याः रथयात्रा चलति वीति इस् रोड वीதி சொல்றோம் தமிழ்ல वीत्याः स्ट्रीट कार स्ट्रीट so therefore the रथयात्रा तत्र भवति इति कारणेन अनन्तरं वृक्षात् पुष्पं नैव भवतु चिन्ता मा भवतु अनन्तरं वृक्षात् पर्णानि पतन्ति शिशिर ऋतौ वृक्षात् पर्णानि पतन्ति fall season all leaves drop na karnah because there are karnabhyam dvivachanam asti karnabhyam kundalani nishkasya kundalabhyam iti vaktavyam unless he has 4-5 kundalas in one karnabhyam itukte kundalabhyam iti vaktavyam kundalani iti asti bhavantu kinchit stock extra stapitavan syat अग्नेः ज्वालाः प्रचण्डाः उद्भवन्ति गाम्भीर्येण भक्तः तत्र भक्तः विष्णोः वरं प्राप्नोति सवितुः सन् सवितुः प्रकाशः ओम तत्सवितुः वरेण्यं गायत्री मंत्रस्य सवितुः इति वदामः किल अस्तु अस्माकं पुरतः अलोकः महोदयः आगतः सः अत्र एकम् इदमिदानीमेव भारतीय संस्कृति विषये PhD कृतवान् सांख्य विषये PhD कृतवान् अस्ति तस्य स्वागतं वयं कुर्मः प्रोफेसर आलोक अस्तु सांख्य तथा आधुनिक सैकालजी इत्यादि विषये उपयुज्य XLRI मध्ये सः समापितवान् तस्य PhD थीसिस् उत्तममस्ति अहं किञ्चित् पश्यन् आसम् तस्य विशेषतया अस्ति yes used Sankhya and Bhava and all that and applied it to modern एवं उभयोः सम्बन्धी कृत्वा पश्यन्तु अत्र प्रसिद्धश्लोकाः भगवद्गीतातः सर्वं पञ्चम्यां विभक्त्याम् अस्ति पश्यन्तु ध्यायतो विषयान् पुंसः संगस्तेषु उपजायते संगात् फ्रॉम अटैचमेंट फ्रॉम कांटेक्ट संगात् संजायते कामः कामात् फ्रॉम कामा यू गेट क्रोध कामात् क्रोधः अभिजायते क्रोधात् भवति सम्मोहः ए लीड्स टू बी फ्रॉम ए यू गेट बी फ्रॉम बी यू गेट सी फ्रॉम सी यू गेट डी एवम् अस्ति अत्र इक्वेशन क्रोधात् भवति सम्मोहः सम्मोहात् स्मृति विभ्रमः योर मेमोरी स्टार्ट्स failing you स्मृति विभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति you will perish 7-step process to perish एवं कृष्णः तत्र 7 steps 5 steps इति मैनेजमेंट पार्लन्स् मध्ये वदन्ति किल अत्रापि 7-step process to नाशनम्
सर्वनाशनं कथं करणीयम् इति अस्माभिः स्वनाशनं करणीयम् एतद् अस्माभिः व्यक्तित्वं कथं वर्धनीयम् अलोक् महोदयेन तस्मिन् विषये एव संशोधनं कृतम् आसीत् विशेषतया सर्वम् अत्र पश्यन्तु संगात् कामात् क्रोधात् सम्मोहात् स्मृतिभ्रंशात् बुद्धिनाशात् एतत्तु अतिविशेषः तृतीय अध्यायम् अस्ति यदि बहु विशेषः अस्ति अन्नात् भवन्ति भूतानि पर्जन्यात् अन्नसम्भवः यज्ञात् भवति पर्जन्यः तैत्तिरीयोपनिषदे बहु विशेषतया एतद् विषयः उक्तः आसीत् अन्नं ब्रह्मेति व्यजानातीति अन्नाद्येव कल्विमानि भूतानि जायन्ते तथैव अत्र अस्ति अन्नात् भवन्ति भूतानि पर्जन्य फ्रॉम रेन कम्स फूड फ्रॉम फूड कम्स बीइंग्स पर्जन्यात् अन्न संभवः फ्रॉम रेन कम्स फूड यज्ञात् भवति पर्जन्यः फ्रॉम द गुड एक्ट्स ऑफ यज्ञ रेन कम्स यज्ञः कर्म समुद्भवः यज्ञ इज रेसिडेंट इन द कर्म दैट वी डू that must preserve the yajna evam tatra sarvam panchamyam vibhaktyam asti so from to iti sarvam panchami vibhaktyam eva asmabhi vaktavyam iti udaharanam aham tatra stapitavan asmi panchamyam kakarah atra asti kah ke kani iti vayam uktavantah kutah from where तः मीन्स फ्रॉम पंचमी तः इति वक्तुं शक्नुमः इति उक्तवान् विद्यालयात् इति वक्तुं कष्टम् अनुभवति विद्यालयतः पाठशालातः सुलभः भवति अत्र पश्यन्तु अत्र भिन्न भिन्न रीत्या वक्तव्यम् अस्ति अत्र विद्यालयात् लक्ष्म्याः पाठशालायाः एतत् सर्वं कष्टं भवति किल कम् एवं कर्तुं शक्नुमः तत् नामपदं स्वीकुर्वन्तु अत्र नामपदः विद्यालयः विद्यालयतः प्रातिपदिकं स्वीकुर्वन्तु विद्यालयतः पाठशालातः एकवचने पाठशालातः विद्यालयतः नगरतः सर्वं प्रातिपदिकं सुलभतया वक्तुं शक्नुमः प्रातिपदिकं दट् रूट् अलोन् स्वीकृत्य तः इति वक्तुं शक्नुमः एकवचनमेव तस्मादेव कुतः इत्युक्ते फ्रॉम वेर् तः भवति किल तत्र तस्मादेव फ्रॉम वेर् पंचम्याम् एव भवति भवान् कुतः आगच्छति भवान् कुतः आगच्छति अहं कार्यालयात् आगच्छामि अहं गृहात् आगच्छामि अहं कक्षात् अन्यकक्षात् अत्र आगच्छामि सो पंचमी विभक्तस्य उत्तरमपि पंचमी विभक्ति एव प्रायशः भवति फ्रॉम वेर् आर यू कमिंग आई एम कमिंग फ्रॉम हियर आई एम कमिंग टू न वदामः वेर् आर यू कमिंग फ्रॉम आई एम कमिंग फ्रॉम पंचम्यां प्रश्नः पंचम्याम् उत्तरमपि भवति एवमेव भवति भवान् कुतः आगच्छति रमा कुतः एतानि वस्तूनि आनीतवती फ्रॉम वेर् डिड शी ब्रिंग ऑल दीस् आइटम्स कुतः एतानि वस्तूनि आनीतवती भवत्यः सर्वाः प्लूरल् भवत्यः सर्वाः स्त्रीलिङ्गस्य बहुवचनं कुतः पुस्तकं प्राप्तवत्यः where from did you get all these books where from did you get these books kutah from where you have to put sarva right ha you can't directly use karta bahuvachane asti कर्ता संबंधस्य विशेषण पदमपि बहुवचने अस्ति तस्मात् एव क्रियापदम् अस्ति बहुवचने अस्ति एतत् स्त्रीलिंग बहुवचनं तस्मात् एतदपि स्त्रीलिंग बहुवचनं तत्रैव सम्बन्धः अन्यत्र सम्बन्धः न प्रश्नं से उत्तरम् न आवश्यकं सर्वः न इस् आल् फ्रिल्स् these are all the add-ons you can remove it bhavatyah sarva means all of you evam so kutah iti kakarasya nutana prayogah asti kutah ityukte from where sthana vishaye अथवा पुस्तकं इत्यादि वस्तूनि विषये सर्वत्र वक्तुं फ्रम् इति अस्माभिः प्रश्नः करणीयः भवति कुतः इति पदस्य प्रयोगं भवति
सो कुतः आगच्छति, कुतः एतद् आनीतवान्, कुतः एतद् प्राप्तवान् भवन्तः इत्यादि यदि वयं अभिप्राय प्राप्तव्यः, भवती सर्वकृत अभिप्राय प्राप्तव्यः. कुतः अभिप्रायः फ्रॉम वेयर, फ्रॉम वेयर शुड आई गेट द ओपिनियन? You are getting these ideas. भवत्यः न, भवती कुतः एतादृश अभिप्रायाः प्राप्नोति? Where are you getting all these ideas from? भवतु. भवान् यदिना कुतः गच्छन्ति? भवान् यू ह्यः कुतः फ्रॉम वेयर गो? वेयर यू नेवर, कुत्र यू नेवर पृष्टवान्, कुत्र पृष्टव्यं, कुत्र मीन्स वेयर, कुतः मीन्स फ्रॉम वेयर. दिस इज पंचमी. कुतः इज फ्रॉम वेयर, फ्रॉम वेयर आगच्छन्ति. कुतः आगतवान् इति पृष्टव्यं, कुतः गतवान् इति न पृष्टव्यं. कुत्र गतवान्, कुतः आगतवान्, कुत्र गतवान्, कुतः आगतवान्. एवं कुतः इति ककारस्य प्रयोगः प्रश्नार्थम् उपयोगं भवति. कुत्र इत्युक्ते वेर्, कुतः मीन्स् फ्रॉम वेर्. तस्मादेव अहं वदामि, ह्यः प्रातःकाले भवान् कुत्र गतवान्? देहलीं गतवान्. ह्यः सायङ्काले कुतः आगतवान्? देहलीतः आगतवान्. Bangalore is Bhagyapuri, Kalyanapuri, Bangalore is Kalyanapuri, Hyderabad is Bhagyapuri. एवं लिस्ट अस्ति. किञ्चित् कालात् अनन्तरं परिवर्तयेत् इति अहं मन्ये. बेङ्गलूरस्य कल्याणपुरीम् इति वदन्ति. हैदराबाद इस् काल्ड् भाग्यपुरी. पुरातन रेफरेन्स् यत् कुत्रात् भवेत्. भाग्यनगर, भाग्यपुरी अथवा भाग्यनगर. भवतु. एवम्. अनन्तरं विशेषतया प्रयोगद्वयम् अस्माभिः ज्ञातव्यम्. अत्र पश्यन्तु, एतत् क्रियापदकोष्टकं स्वीकुर्वन्तु. अत्र लास्ट् बट् वन् पङ्क्तिं पश्यन्तु. लास्ट् बट् वन् सर्वम् अस्माभिः ज्ञातं. गच्छति अस्माभिः ज्ञातं, गमिष्यति अस्माभिः ज्ञातं, भविष्यत्कालः. गच्छतु प्रार्थना समये, गतवान् भूतकालप्रयोगः. एतत् सर्वम् अस्माभिः ज्ञातम्. इदानीं गत्वा इति त्वान्तप्रयोगः. त्वा अन्तः, त्वा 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 इति अस्ति. त्वान्तप्रयोगः. एतत् उत्तमः प्रयोगः. एवमस्ति. तत्र प्रथमम् एकं कार्यं करिष्यामि, अनन्तरं द्वितीयं कार्यं करिष्यामि. कार्यद्वयं, क्रियाद्वयम् अस्ति. प्रथमम् एकं कार्यं करिष्यामि, अनन्तरं द्वितीयकार्यं करिष्यामि. उभौ अपि मिलित्वा एकस्मिन् वाक्ये वक्तव्यम् इति चिन्तयन्तु. उदाहरणार्थम्, अहं गृहं गतवान्. फस्ट् सेण्टेन्स्. सेकेण्ड् सेण्टेन्स्, ऐ हेड् मै फुड्. भोजनं कृतवान्. एतत् सर्वं एकस्मिन् वाक्ये वक्तव्यं चेत् प्रथमक्रिया यत् अस्ति तस्य त्वान्तप्रयोगं करणीयम्. अहं गृहं गत्वा, हेविङ्ग् गान्. गत्वा इत्युक्ते हेविङ्ग् गान्. पठित्वा इत्युक्ते हेविङ्ग् रेड्. स्मृत्वा इत्युक्ते हेविङ्ग् रिमेम्बर्ड्. हेविङ्ग् रिमेम्बर्ड्. सो ऐ एम् नौ कम्बैनिङ्ग् टु सेण्टेन्सेस्. पश्यन्तु, अत्र अहं गृहं गत्वा भोजनं कृतवान्. अहं गृहं गतवान्, अनन्तरं भोजनं कृतवान्. क्रियाद्वयमस्ति. प्रथमक्रिया द्वितीयक्रिया प्रथमक्रियायाम् अनुसरति. इट् फालोस्. तस्मात् प्रथमक्रियायाः त्वान्तप्रयोगं कृत्वा एकस्मिन् वाक्ये एव वयं वक्तुं शक्नुमः. पुट् इट् इन् वन् सेण्टेन्स्. अहं पाठशालां गत्वा अध्यापकं दृष्टवान्. अहं पाठशालां गतवान्, अध्यापकं दृष्टवान्. ऐ वाण्टेड् टु मीट् द टीचर्. सो ऐ एम् टेलिङ्ग् इट् टु सेपरेट् सेण्टेन्सेस्. अहं पाठशालां गतवान् वाक्यं, प्रथमं वाक्यं. द्वितीयं वाक्यं, अध्यापकं दृष्टवान्. इदानीम् अहं वदामि, अहं पाठशालां गत्वा अध्यापकं दृष्टवान्. इट्स् फालोस्, वन् फालोस् द अदर्. तत्र पश्यन्तु, किञ्चित् उदाहरणं कृत्वा वयम् एतत् पङ्क्त्यां वयं किञ्चित् प्रयत्नं कुर्मः. ह्यः अहं राजधानीं गत्वा प्रत्यागतवान्.
तदेव अहं कृतवान्। ह्यः प्रातःकाले राजधानीं गत्वा सायङ्काले प्रत्यागतवान्, तदेव अहं वदन् अस्मि। गत्वा आगतवान्, प्रथमक्रिया त्वान्तप्रयोगः, द्वितीयक्रिया किमपि कालस्य उपयोगं गत्वा आगमिष्यामि अपि वक्तुं शक्नुमः। अहं राजधानीं गत्वा एकमासात् अनन्तरम् आगमिष्यामि, भवान् कृपया मम गृहं गत्वा अनन्तरम् आगच्छन्तु, प्रार्थनामपि कर्तुं शक्नुमः। तस्य क्रियापदस्य उपयोगे किमपि कुर्वन्तु, यदि अटैच् करणीयं त्वान्तप्रयोगः करणीयम् इति एव अहं वदामि। सर्वे जनाः स्नानं कृत्वा अथवा स्नात्वा, एतत् कष्टं भवति चेत् स्नानं कृत्वा इति तथैव कृ धातु उपयोगाय भवति। अहं तत् प्रदर्शितवान् एकस्मिन् दिने। स्नानं कृत्वा अनन्तरं देवालयं गच्छन्ति सर्वे जनाः। द्वितीया विभक्ति गच्छन्ति is connected with the karta through this. The act of going is connected to the karta through this. That's why it is an object, karma. Devalayam gachanti. Karta and kriyapadasya sambandha eva karma. Snan has been done. Snanam kratva. We can take out anantaram. न आवश्यकम्, अनन्तरमपि न आवश्यकम्। अंडर्स्टूड। अस्तु, भवत्यः दीनजनाय आहारं दत्वा खादन्तु। अनन्तरम् अत्र निष्कासितवान्। इफ् यु वाण्ट् टु बि लिटिल मोर एक्सप्रेसिव यू कैन ऐड। तत्र अशुद्धता इति न, परन्तु यत् भवता उक्तं तत् सत्यमेव, सत्यमेव। भवत्यः दीनजनाय आहारं दत्वा खादन्तु। अनन्तरम् अत्र अत्यावश्यकं भवति। किमर्थम् इत्युक्ते अत्र अनन्तरम् इति वयं न स्थापयामः। अहं भोजनं कृत्वा अनन्तरं दीनजनाय ददामि। यदि तत् अन्यथा कर्तव्यम्, अनन्तरं तत्र स्थापनीयम्। फस्ट् यू गिव् देन् ईट्। हियर् द फस्ट् इस् नाट् कमिङ्ग्। यू केन् कीप् इट् असैड्, ईट् एण्ड् देन् गिव्। तत्र अनन्तरम् आवश्यकम्। रामः तस्य मित्रं मिलित्वा सुदीर्घं सम्भाषणं कृतवान्। सो मित्रस्य गृहं गत्वा तं मिलितवान्। एक्ट् 1। एक्ट् 2 he had a long conversation. उभयोपि मिलित्वा एकस्मिन् वाक्ये एव वयं स्थापितवन्तः। इदानीं रामः तस्य मित्रं मिलित्वा सुदीर्घं सम्भाषणं कृतवान्। इदानीं वदन्तु, बहूनि तत्र कर्तुं दीर्घं सुदीर्घं कृतवान् करोतु। दैट्स् व्हाई आई सेड भवान् मम गृहम् आगत्य मां मिलन्तु। यू कम एंड प्लीज मीट मी एट माय हाउस। तत्र प्रार्थना। मिहिरः चेन्नै गत्वा तस्य मित्रं मित्रेण सह भाषयिष्यति। इट मे बी इन फ्यूचर। See, Act 1 follows Act 2. The Act 2 may be in future. Act 1 tense is न आवश्यकम् इदानीम्। एतत् precedence constraint एव भवति। Act 1 also can be in the future. न आवश्यकम्। Act 1 is only a precedent to the final act. तस्मात् तस्य tense न आवश्यकम्। Final act मध्ये एव tense आवश्यकम्। Act 1 मध्ये tense नास्ति तत्र। Tense is not required, but no. attacks can happen in the future. That is, it is implied. It is implied by. न आवश्यकं। किमर्थम् इत्युक्ते अहम् अत्र गच्छामि, त्वं परश्वः मेलिष्यामि। तस्मात् उभयोपि भविष्यत्काले करणीयम् इति न, परन्तु इट् मियर्लि सेस् Act 1 इस् कनेक्टेड् टु Act 2। तस्मात् Act 1 किम् अस्ति, तस्य कालस्य विशेषः नास्ति। तत्र कालस्य प्रयोगः द्वितीयक्रियायाम् एव अस्ति। So the first example, if I substitute here with shwa, प्रत्यागमिष्यामि भवति। The श्वः will make the final one as प्रत्यागमिष्यामि। मध्ये Act 1 कदा अभवत् इति प्राधान्यतया न आवश्यकम्। प्राधान्यः तत्र नास्ति। प्राधान्यः द्वितीयक्रियायामेव अस्ति। वचन एवं लिंग परिवर्तनाय कुत्र नैव। द्वितीयक्रियां किम् अस्ति तत् अनुसारेण स्थापयतु। प्रथमक्रियायाः त्वान्तप्रयोगः करोतु।
तत्र वचनस्य लिङ्गस्य इत्यादि किमपि नास्ति तत्र अवगतम् अत्र कृष्णः प्रतिभानुवासरं प्रातः काले all these are frills I could have removed all that कृष्णः उत्थाय धावति he gets up and then goes for a jog अन्य सर्वं फ्रिल् अत्र किञ्चित् सुदीर्घं कृतवान् वाक्यस्य कृष्णः प्रतिभानुवासरं एवरी सन्डे प्रतिभानुवासरं प्रातः काले उत्थाय कदा उत्थाय इति तत्र किञ्चित् विशेषणपदं स्थापितवान् मुख्य अंशः अत्र किं प्रथमः क्रिया सः उत्तिष्ठति इति प्रथमक्रिया सः धावति इति द्वितीयक्रिया तथैव अत्र प्राधान्यः भवति तस्य उत्थाय इति करणीयम् अन्य सर्वं न आवश्यकं कृष्णः उत्थाय धावति पर्याप्तं समीचीनवाक्यमेव अन्य सर्वम् इट् इस् ओन्ली मे क्लारिफैयिङ्ग् इट् कृष्णः प्रतिभानुवासरं प्रातःकाले उत्थाय 1 घण्टा तावत् अप टू एन आवर धावति रन्स तावत् अप टू दैट up to an hour तावत् is used up to that up to an hour इति अस्माभिः यदि वक्तुम् इच्छामः 1 घण्टा तावत् up to an hour you do we say no up to an hour you do that up to an hour up to वक्तव्यं चेत् तावत् इति or you go up to that place तावत् दूरं गत्वा आगच्छतु तावत् दूरं गत्वा आगच्छतु to put a limit तावत् एतस्य विशेषप्रयोगः प्रतिभानुवासरे इस् प्रतिपद यदि प्रति वयम् उपयोगं कुर्मः भानुवासरं दट् इस् अ रूल् प्रतिभानुवासरे न भानुवासरे मीन्स् एकस्मिन् भानुवासरे प्रति इति वदति इट् बिकम्स् भानुवासरं तद् व्याकरणस्य विषयः प्रतिभानु उत्तमः प्रश्नः प्रतिभानुवासरे इति वक्तव्यं तत्र प्रतिभानुवारम् इति वयम् उक्तवन्तः व्याकरणस्य विषयः एतत् दिने दिने प्रतिदिनं सत्यं तथैव दिने दिने इति वक्तव्यम् अथवा प्रतिदिनम् इति वक्तव्यं प्रति इति वयम् उपयोगं कुर्मः दिनं भवति having got up he was sleeping no uttishtotishtha govinda uttishta uttaya getting up suprabhatam uttishtotishtha govinda uttishta garudaध्वजा एव वयं वदामः प्रातःकाले that prayoga is uttaya that is exactly what is called actually एवम् अस्ति एतत् सर्वं त्वान्त प्रयोगः इति is called ल्युप् अन्तः इति ल्या इति भवति तत्र किमर्थम् इत्युक्ते तत्र विसर्गः अस्ति पश्यन्तु अत्र उपसर्गः अस्ति अत्र these are all pure verb when there is a upasarga agachati vismarati yesterday I talked about upasarga when upasarga comes twa will become ya it's called lyap it's called lyap in vyakarana it's a lyap pratyaya actually so ya it will become you just see udaharanani pashyantu tasmat eva pratak stapitavan etasam upasarga samprakshalya in fact pra itself is a upasarga sam is another upasarga kshalayitva if it is very it's just kshala then kshalayitva kshalya prakshalya samprakshalya so if you have upasarga before the verb ya twa will become ya evam chintayantu twa will become ya because upasargaah tatra stapitaah santi tat twanta prayogah na tad lyap iti vyakarane evam vadanti lyap grihe pitarau दूरदर्शनस्य पुरतः उपविश्य सदा दीर्घ नाटकानि पश्यन्ति टेलीसीरियल दिस मेगा सीरियल्स विशित्वा otherwise it will be vishitva if it had been like that Vishya would be vishitva because upa is there wish is the dhatu enter that's why you get a visa for entering wish to enter pravesh graha pravesh it all comes from a dhatu wish means to enter if you know one route you can pravesh
वदामः किल पत्रम् उल्लेख्य who is added there लेखन लिखित्वा if it is just lik dhatu लिखित्वा because it is who is added to it उल्लेख्य having written the letter adhikarinam preshayatu send it to your boss so etasya meaning same प्रयोगे किंचित भिन्नः अस्ति किमर्थम् इत्युक्ते तत्र उपसर्गाः सन्ति तस्मात् त्वा न भवति या भवति कदा लबन्धम् उपयोगं करणीयम् इति तत् उपसर्ग यदि वयम् उपसर्गाणि स्थापयामः क्रियापदे लेप् भवति कदा त्वान्तम् उपयोगं करणीयं कदा लबन्धम् तथैव वदामि अहं लिखित्वा इति इट इज माय चॉइस आई कुड हैव सेड पत्रं लिखित्वा अधिकारिणं प्रेषयतु इति विसर्गं when to use this is lucky because उपसर्गः अर्थस्य पोषणं करोति उपसर्गः अन्य अर्थस्य अन्यत्र नयति भवान् तद् निर्णयं करणीयम् अहं वक्तुं न शक्नोमि प्रक्षाल्य वदति वा संप्रक्षाल्य वा इति युवर चॉइस तोषयित्वा वा सन्तुष्य वा तोषयित्वा सन्तुष्य so if you want to be very positive you want to add some also that is your choice तत्र नियमः कोऽपि नास्ति यदि वयम् एवमेव वदामः यदि उपसर्गः अस्ति तावदेव वयं वक्तुं शक्नुमः तोषयति इति वक्तव्यं वा सन्तुष्यम् इति वक्तव्यं वा मम चायिस् न भवतः चायिस् लेखनं वा उल्लेखनं वा भवतः चायिस् मम चायिस् न तत्र तत् भवन्तः निर्णयं कुर्वन्तु बिकास् दट् उपसर्गास् आर् मेकिङ्ग् इट् मोर् एक्स्प्रेसिव् दट् इस् युवर् चायिस् बट् वयम् एवमेव वदामः यदि उपसर्गस्य प्रयोगं कुर्वन्ति अत्र आगच्छन्तु तावदेव वक्तुं शक्नुमः उपसर्गं कदा करणीयम् इति अहं न जानामि भवान् एव जानाति किञ्चित् प्रौढता भवति किञ्चित् गाम्भीर्येण वक्तव्यं चेत् उपसर्गस्य प्रयोगः भवति एव यदा कदापि विसृज्य सृ धातु तस्य विसृज्य अभवत् वि इस् उपसर्ग दैट्स् व्हाई इट बिकम विसृज्य धातु सृ सृजति विसृज्य एवम् अभवत् all these are called लेप् व्याकरणस्य विषये किञ्चित् मध्ये मध्ये किञ्चित् उदाहरणं पश्यामः वयम् एकोनविंशतिः अधिक 100 एकोनविंशतिः अधिक 100 पेज राहुलस्य ततः आरम्भं कुर्मः भवान् वदतुम् इच्छति किमपि रमेशः पठनं तत्र क्रियाद्वयम् अस्ति पठनं गम् इति गच्छति इति उभौ अपि अस्ति तस्मात् उदाहरणं पश्यन्तु रमेशः पठित्वा हैविंग स्टडीड गच्छति गोस् प्रथमक्रिया त्वान्तप्रयोगः द्वितीयक्रिया गच्छति इति भवान् वदतु राहुलः द्वितीयस्य बालिका स्मृत्वा she remembers and writes having remembered she writes स्मृत्वा लिखति ध्यात्वा वदति किञ्चित् ध्यानं कृत्वा वदति अनन्तरं सा सीता दृष्ट्वा न सा चतुर्थवाक्यं न अत्र सा चिन्तयित्वा
कार्यं कृतवती. She thought and then did. She thought before doing things. एवं वदति. चिन्तयित्वा कार्यं कृतवती. अनन्तरं वधुः स्मृत्वा अरुदत्. Cried. After marriage, I think, just going, I think, स्मृत्वा अरुदत्. रोदनं कृतवती इति. अनन्तरं गोविन्द. शिशुः दाव्यन. अत्र उपसर्गः किम् अस्ति? दावित्वा. किं भवति? दावित्वा इति अहं मन्ये. दावित्वा. धावयित्वा वा दावित्वा वा? दावित्वा पतितवान्. शिशुः, the child jumped and then fell. कार्तिक, पुस्तकं नास्ति? सा रचयित्वा दास्यति. They receive the mala and then give. रचयित्वा दास्यति. अनन्तरं साधवः स्थित्वा. स्थानं स्थित्वा. Having stood. स्थित्वा. साधवः स्थित्वा ध्यायन्ति. स्थित्वा. अनन्तरं गमिष्यामि. by walk actually. चलित्वा इति अन्य प्रायः मनस्य चञ्चलविषये अपि ते वदन्ति. मूव्मेंट, बेसिकली इट इज मूव्मेंट. अनन्तरं एषः अटित्वा आगतवान्. अटित्वा आगतवान्. he went here and there and then came. अटित्वा आगतवान्. सो तस्मात् अत्र पश्यन्तु, यदि क्रियाद्वयम् अस्ति, प्रथमक्रियाः एवं कृत्वा द्वितीयक्रियाः यत्किमपि वक्तव्यं तादृशम् अस्माभिः वक्तव्यमस्ति. 125. तत्र उपसर्गाः सन्ति. तस्मात् कथं करणीयम् इति अस्माभिः ज्ञायते. साहित्यं प्राचीन. वदतु. प्रक्षालयति बिकेम् प्रक्षाल्य. किमर्थं? ते प्र इति उपसर्गस्य उपयोगम् अभवत्, तस्मात् लेप् अभवत्. प्रक्षाल्य. द्वितीयं वदतु. आ प्लस् गच्छति. आगत्य. गच्छति इत्युक्ते गत्वा. आगच्छति इत्युक्ते आगत्य. किमर्थम्? उपसर्गः अस्ति, य भवति. आगत्य. अनन्तरं प्र प्लस् नमति. प्रणम्य शिरसा गौरीं गौरीपुत्रं देवीं गौरीपुत्रं विनायकम् इति श्लोकः अस्ति किल. प्रणम्य शिरसा. प्रणम्य, हैविंग वर्शिप्ड. अनन्तरं वि प्लस् गणयति. विगणन्य, परिगणन्य इति उदाहरणमस्ति अत्र. विगणन्य. विगणन्य इति जातः तत्र. परि उदाहरणमस्ति. गणन्य एव भवति. अनन्तरं शिवमणि. Vibhakti we apply to nouns, but these are verb forms. These are verb forms. But you are teaching. No, these are all mood. Tense mood iti asti. Here the verb is the past tense present tense is not important. It is a mood. It is actually communicating. So in a verb there is something called tense and moods. These are mood.
निर्गत्य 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 For the sake of separation, because there are two verbs coming. No, this kriya is less important for kala. Kala is gone. So on the adella and past and present is anavasya. It's a mood. We are communicating a mood here. Uttaya, Uttaya, having got up. Uttishtata, Jagrata iti Vivekanandaha uktavantaha syat. And the Uttishtata tasya Uttaya. Uttaya. Anantaram, Girisha. Samstapya. Tatra yakara, because of gana, dhatu gana evam bhavati. Samstapya. Well established, having well established. Samstapya. Anantaram? Anubhuya. Bhu dhatu. Tasmadeva dhatu asmabhi jnatavyam. Bhu dhatoho bhavati iti tasya parinamaha bhavati. Anubhuya. Anubhuya. धातु यदि वयं जानीमः तस्य सुलभतया भवति. अनुभूय, भू इति धातु, तस्मात् भू देन् ल्यप्, य अनुभूय. अनन्तरं संहार्य, संहारं, संहार्य, संहार्य, हैविंग किल्ड, संहार्य, संहरति, संहार्य, संहृत्य न संहार्य एव इति संहृत्य हरति संहार्य एव भवति इति अहं मन्ये. एक्चुअली संहृत्य इति भवतव्यम्. I think there is a व्याकरण treatment. संहार्य I think some guna will come, R will become संहृत्य वा संहार्य वा एवं वा गुणा वर्मोन् भवति संहार्य संहृत्य पश्यामः. संहृत्य इति एव भवितव्यं. मम दृष्ट्या संहार्य इति भवति. किं संहृत्य अस्ति वा? अस्तु, संहृत्य एव अस्ति अत्र. संहृत्य एव सत्यं. सम्यक् हरति पक्का. संहृत्य संहारं, सूरसंहारम् इति वदन्ति किल, संहारं संहृत्य. अनन्तरं कैः उक्तम्? परिवेश्य. अनन्तरं परित्यज्य. सर्वधर्मान् परित्यज्य मामेक शरणं व्रज. उपहास्य, उपहास्य. एतस्य धातु अस्माभिः ज्ञातव्यं किञ्चित्. अनन्तरम् उपकृत्य. कृ कृ इस् द धातु. उपकृत्य, उपकृत्य, उपकारं कृत्वा, उपकृत्य. अनन्तरं समाप्य. आप्नोति एतत् सर्वं गणस्य परिवर्तनं तिङन्तस्य भवति. समाप्य, हैविंग फिनिश्ड, समाप्य, कार्यं समाप्य. वाल्मीकि रामायण संक्षिप्य सर्वान् लोकान् सुसंहृत्य सबभूतान् सचराचर पुनरेव सृष्टुं शक्तो रामो महायशः. So Hanuman has just said Ravana. Yes. That is where the Sanskrit Prayoga is. Sanskrit I have not seen mostly. संहृत्य दृष्टवन्तः वयं. संहृत्य अस्ति. 126 शीघ्रतया वयं पश्यामः. 126. तत् वयं त्यजामः. तत् तादृशमेव भवति. अनन्तरं पश्यामः. विल् जस्ट् गो टु द नेक्स्ट्. अनन्तरं वारम् इति प्रयोगः अस्ति. वारं, वारं वारं मीन्स् अगैन् अण्ड् अगैन्. कति वारं मीन्स् हौ मेनि टैम्स्. टाइम्स्, इफ् यू वांट आस्क 5 पंचवारं,
5 times. Times iti vadamah kila. 5 times I want to write. Panchavaram aham likami. Evam varam iti padasya times iti अर्थः भवति. तत्र उत्तमरीत्या एकं लघु सम्भाषणः अस्ति, तत् पश्यामः वयं. सर्वं वारस्य विषये एव अस्ति. अस्मिन् पेज् मध्ये वयं किञ्चित् पश्यामः. पश्यन्तु, अत्र रवि तथा कार्तिकयोः सम्भाषणः अस्ति पेज् 116 मध्ये. रवि तथा कार्तिकयोः सम्भाषणं तत्र अस्ति. अहं पठामि, भवन्तः पश्यन्तु. रविः वदति, मित्र, अहं पाठं पठितवान् किन्तु स्मरणं न भवति. अंडर्स्टैंड व्हाट इट इज नाउ. आई डोंट हैव टू एक्सप्लेन एनीथिंग. कार्तिकेय पृच्छति, भवान् कति वारं पठितवान्? कति is how many, but varam makes it how many times. कति वारं पठितवान्? रविः एकवारं पठितवान्, तस्मादेव सः न स्मरति, तस्य स्मरणं नास्ति इति जातं. कार्तिकेयः वदति, मित्र, एकवारं न पर्याप्तं. पर्याप्तं इनफ. पर्याप्तं मीन्स इनफ, न पर्याप्तं मीन्स नॉट इनफ. एकवारं न पर्याप्तम्. अद्य आरभ्य भवान् द्विवारं त्रिवारं वा पठतु. वा मीन्स दिस आर दैट, एटलीस्ट वा मीन्स आर. 2 or 3 times इति वदामः किल. द्विवारं त्रिवारं वा पठतु. सन्तोषः, oh, another fellow has joined. Santosha has joined now. Pravishya, he is entering. Pravishya, पश्यन्तु तत्र लेप् उपयोगितवन्तः. प्रविश्य, having entered. लेप् प्रविश्य, he is entered. हरिः ओम् इति वदति सः. हरिः ओम्. कार्तिकेयः अस्ति किम्? कार्तिकेय, अहो सन्तोष, स्वागतं. सो he welcomes him. Oh, happy to see you here. सन्तोषः, किं भोः, प्रातःकालात् आरभ्य बहुवारं भवते दूरभाषण अकरवम् is a past tense actually, we are not introduced that. कृतवान् इति चिन्तयन्तु. कृतवान्, किन्तु कोऽपि न स्वीकरोति. Nobody is picking up the phone. न स्वीकरोति. कार्तिकेयः, ह्यः आरभ्यस्य उपयोगमपि अधिकमस्ति अत्र पश्यन्तु. ह्यः आरभ्य एव दूरभाषा सम्यक् नास्ति. एतत् BSNL इत्युक्ते एकमासम् एतादृशमेव भवति. तद् किम् इति अहं न जानामि. BSNL वा अथवा अन्यत् प्रैवेट् वा अहं न जानामि. तत् ह्यः आरभ्य दूरभाषा सम्यक् नास्ति. 5 वारं 6 वारं वा दूरभाषाकेन्द्राय सूचनां दत्तवान्. देन् इट् इस् BSNL ओन्ली. 5 or 6 times I have informed them. सूचनां वा दूरभाषाकेन्द्राय, सेण्टर्, टेलिकाम् सेण्टर्. सूचना स्त्रीलिङ्गं, सूचनां द्वितीया विभक्ति, सूचनां दत्तवान्. सो I informed them 5 or 6 times. अस्तु, अहं गच्छामि. श्वः आरभ्य परीक्षा भविष्यति. सो रवि wants to go from this conversation. कार्तिकेयः, चायं स्वीकरोतु भोः. टेक् टी. स्वीकरोतु, प्रार्थना तत्र. कृपया स्वीकरोतु. चायं स्वीकरोतु भोः. भवान् प्रथमवारं मम गृहम् आगतवान्. यु कम् फॉर द फर्स्ट टाइम टू माय हाउस. प्रथमवारं टाइम्स उपयोगं पश्यन्तु तत्र. प्रथमवारं मम गृहम् आगतवान् अस्ति. रविः वदति, मास्तु भोः, सप्ताहे एकवारं मङ्गलवासरे व्रतम् आचरामि. अद्य मङ्गलवासरः इति दृश्यते. सप्ताहे एकवारं मङ्गलवासरे व्रतम् आचरामि. अतः इदानीं मन्दिरं गच्छामि. नौ ऐ एम् गोयिङ्ग् टु द टेम्पल्. अस्तु, धन्यवादः रवे, पुनः मिलामः. तत्र वारस्य आरभ्य इत्यादि समीचीनतया प्रयोगः अस्ति. वारम् इत्युक्ते टाइम्स्. सो यत्र कुत्रापि टाइम्स् उपयोगं करणीयं. वारम् इति तत्र स्थापयन्तु. कार्तिकेयः अस्ति किम्? अस्ति किं सम्भाषणे किञ्चित् अन्यथा भवति. स्लाङ्ग् मारि नाम चिरस्मै कोञ्चं व्याकरणतोड हियर् द एम्फसिस् आन् सम्भाषण. तस्मात् एवं भवति. किम् इति वदन्ति एव. व्याकरणशुद्धता अधिकम् उपयुज्य वयं सम्भाषणं कुर्मः चेत् सर्वे पलायन्ति एव. तस्मात् किञ्चित् लैसेन्स् अस्ति एव, सर्वत्र अस्ति किल तादृशस्य उपयोगः. Is he there? He is saying Kim
இருக்கிறாரான்னு கேட்கிறாரு. லைக் தட். போஹோ. Boho is hey. In modern English, hi, hey, come here. With respect. This is with a lot of respect. Boho means with a respect, sambodhana, vocative. It's a vocative, this thing in a sambodhana, with a lot of respect. Boho katamasti means with a lot of respect, how are you, sir? Like that. Anantaram chaturthi vibhaktim pashyama idanim. Chaturthi, vayam pashyantu ekanimisham. Ramaha iti vayam Ramasya bhavataha nama kim iti vayam arambam kritavantaha, which is sixth case. Anantaram vayam Ramaha, aham Ramaha, aham Mahadevah iti prarambam kritavantaha. Anantaram saptami vayam kritavantaha, Rame, Nagare, Grihe, Pustake, comparative Rameshu, Nagareshu ityadi vayam kritavantaha. Panchami api dvitiyam asmabhi kritam, Ramam. कर्ता तथा क्रियापदस्य संबंधः द्वितीया विभक्ति कर्म इति अहम् उक्तवान्. द्वितीया विभक्ति रामम. पुस्तकं रामम ददातु. दिस एक्ट ऑफ गिविंग बाय मी इज कनेक्टेड बाय रामा. दैट्स व्हाई रामम द्वितीया विभक्ति अस्माभिः कृतम्. अनन्तरं रामात् इति वयम् उक्तवन्तः. पंचमी इदमिदानीमेव दृष्टवन्तः. वयं चतुर्थीं पश्यामः. चतुर्थीं तथा द्वितीय विभक्ति एव सर्वासु स्तोत्रासु सर्वाणि स्तोत्राणि यदि भवन्तः पश्यन्ति तत्र चतुर्थीं भवति अथवा द्वितीया भवति. किमर्थम् इत्युक्ते यस्कोपि अर्पणीयं टु गिव् चतुर्थी भवति. रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय वाट् नमः. दिस् नमः इस् गिवन् टु आल् दिस्. दैट्स् व्हाई आल् आफ् देम् आर् इन् चतुर्थी. रामाय रामभद्राय रामचन्द्राय रघुनाथाय नाथाय सीताया पतये किं ददामि अहं नमः. These are all different adjectives of Rama. कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः. यत् अर्पणीयं तस्य चतुर्थी भवति. पुत्राय पायसं ददाति. 6, 7, 5 अत्र रामाय भवति. 4 is रामाय. रामात् फ्रॉम रमा. इदानीमेव अस्माभिः दृष्टं. पश्यन्तु, माता पुत्राय पायसं ददाति. gives to that son a cup of payasa. अहं तस्मै पुस्तकं दत्तवान्. सर्वपदस्य सर्वस्मै भवति. सः पदस्य तस्मै भवति. टु हिम् दूरे, एतस्मै समीपे. एतस्मै पुस्तकं दत्तवान्, तस्मै पुस्तकं दत्तवान्. प्रथमदिने वयम् उक्तवन्तः समीपे इत्युक्ते एषः भवति, दूरे इत्युक्ते सः भवति. सः इति पदस्य तस्मै, समीपस्य एतस्मै, सर्वस्य सर्वस्मै. सर्व मीन्स् एव्रीवन्. I gave it to everyone. एवं सर्वस्मै पुस्तकं दत्तवान्. नूतन वाहनाय कति रूप्यकाणि दातव्यानि? For the new vehicle how much should I pay? प्रश्नः अत्र. नूतन वाहनाय कति रूप्यकाणि दातव्यानि? To be paid. कर्तव्यं. कर्तव्यं means to be done. तस्य प्रयोगम् अहं न इंट्रोड्यूस् कृतवान्, निवेदनं न कृतवान्. दातव्यं तत् बहुवचने अस्ति इति तदपि बहुवचने अस्ति. दत्तवान्, अहं दत्तवान्. दातव्यं मीन्स् हाउ मच इस् टु बी गिवन् or must be given. गुरवे नमः इति वदामि किल. गुरवे इत्युक्ते टु द गुरु. तस्मै श्री गुरवे नमः. गुरवे इस् गुरु इति शब्दस्य चतुर्थी. गुरवे
गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां तत्र सर्वं द्वितीयं भवति. Gurave alone is Chaturthi, rest are all Dvitiya. So most of these are coming in stotras. If you see, it will be either in Dvitiya or in Chaturthi. Then Guruve Namaha. To the Guru I am offering. To the Guru. Sarva. But how about the third one? Utan Vanaya. Vahanaya. In order to, for the vehicle, how much? So you can't use English always to perfectly understand this. These kinds of problems will come. To the vehicle, how much should I pay? To the vehicle means in order to get the vehicle, it means that. I understand your problem. But Narendra Modi. दीन जनेभ्यः बहुवचनम् एभ्यः इति भवति. पंचमी विभक्त्यामपि एभ्यः, चतुर्थी विभक्तिमपि एभ्यः. दीन जनेभ्यः, टू ऑल द पोर पीपल. बहुवचनम्, मोर देन वन. बहुवचनस्य प्रयोगः. बहून् उपकारान् कर्तुम् इच्छति. He wants to help them in many ways. कर्तुम् इच्छति. सर्वेभ्यः जनेभ्यः प्रसादं वितरयतु. डिस्ट्रीब्यूट. वितरणम इज डिस्ट्रीब्यूशन. सर्वेभ्यः जनेभ्यः प्रसादं वितरयतु. तत्र if you don't put the pratyaya which is a chaturthi, then it should be in samasa. Then sarva janebhyah iti bhaktavyam. That is allowed. Then it's a single word. You should never split. Samasa. Sarva iti jana iti pradipadikasya attach kritva sarva jana iti abhavat. Tasya chaturthi sarva janebhyah. Kartum shaknumah tatapi. That is called samasa. Samasa pada. Sarve jane sarva. No, that to anyat. Sarve janaha sukinaha bhavantu is first case. Let all people be happy, not to all people. Etat to. Sarva dharman parityajya is samasa pada. Tattu eka samasa pada. If you want to split it, you should say sarvan dharman parityajya. Tasmin vishaye antima kakshayam aham kinchit bhashayami. What I call it as the science of combining words, science of making sentence iti aham kinchit vaktum ichami. Antima dine bhashayaha kidrishasya drishtihi asti iti kinchit science of pronunciation kinchit sarvam aham antima kakshayam kinchit vaktum ichami parashvah. Tada kinchit spashtata bhavati. So sarva dharman parityajya samasa pada. Because sarva plus dharma becomes sarva dharma. Tasya dvitiya bahuvachanam becomes sarva dharman. Dharmasya, the Ramasya Raman abhavat, Dharmasya Dharman abhavat, Sarva Dharma ekam padam, Akarantaha Pullingaha, Tasmat Ramavat, Sarva Dharman. Whereas if you split it, you should say Sarvan Dharman Parityajya. Tatra aham split kritva likitavan asmi. Sarve janaha sukhino bhavantu split abhavat. Sarva janaha na abhavat, Sarve janaha. Na janaha ye survey kuranti road madhe tena. Not the people who are doing survey. Survey jana. Sarve badrani pashyanto. Na. Sarvebhyah janebhyah badrani. No. Survey is plural already. Badrani is plural. Pratak asti. Sarve pashyanto. Etad pratak. No. Bahuvachana. Srilingepi, Pullingepi, Bahuvachana, Dvivachana are same for 4 and 5. So how do we differentiate between? Tat artham asmabhi jnatavyam. Tasya prayogam drishtva asmabhi nirnayam karniyam. Etat dvitiya bhaktyam asti va, chaturthyam asti va, panchamyam asti va iti vakyam drishtva asmabhi jnatavyam. It is unambiguous. Ambiguous na. Tasmat eva bhavati iti kriyapadah asti.
भवति इति भवान् शब्दस्य सप्तमी अपि अस्ति. भवान् शब्दस्य सप्तमी इस् भवति. भवति इस् आल्सो ए क्रियापद. यदि वयं वाक्यं पश्यामः अस्माभिः ज्ञास्यते. तद् दृष्ट्वा वयं निर्णयं कुर्मः. तत्र एम्बिग्यूटि न भवेत्. किमर्थं ते भवति इति एकं क्रियापदम् ऐ मीन् भवति इति एकं पदम् अन्यत् क्रियापदम् अस्ति चेत् एतद् भवति भवन् शब्दस्य सप्तमी इति अस्माभिः ज्ञास्यते. दृष्ट्वा अस्माभिः ज्ञातुं शक्नुमः. किञ्चित् कालात् अनन्तरम् अस्माभिः सम्यक् ज्ञातुं शक्नुमः. सो बोत् आर् सेम्. We will find. Yeah, because the meanings are different. एवं भवति. सेपरेट अलग अलग इति वदन्ति किल हिंदी भाषायाम्. एतत् पृथक् पृथक् भवति. अगेन एंड अगेन. वारं वारं पृच्छतु अहम् उत्तरं ददामि. वारं वारं पृच्छतु अहम् उत्तरं ददामि. कोपं न अनुभवामि. चिन्ता मास्तु. अत्र स्त्रीलिङ्गस्य निवेदिता जनसेवायै जीवनं कृतवती. रामकृष्ण डिसैपल सिस्टर निवेदिता गौर्यै पुस्तकं क्रीणातु. बै बुक फॉर हर. टू फार अत्र फार भवति किल लाइक दैट कार. सो यू हैव टू लुक एट इट फ्रॉम द लैंग्वेज. कः अर्थः अंतिम वाक्यस्य? मम सहोदरी पाठशालाभ्यः तस्याः सर्वाणि पुस्तकानि प्रेषितवती. टू ऑल द स्कूल्स, टू सेवरल स्कूल्स. ऑल स्कूल मीनिंग सेवरल स्कूल्स. पाठशालाः सन्ति. ताभ्यः मम पुस्तकानि अहं प्रेषितवान्. For their use I donated all my books इति अर्थं भवति तत्र बहुवचनस्य. अत्रापि आभ्यः स्त्रीलिङ्गस्य. चतुर्थी पंचमी सदा समानरूपमेव. द्विवचने अपि बहुवचने अपि. परन्तु तत् अस्माभिः ज्ञास्यते. तत्र क्लेशः न भवति. Which one? सर्वाणि अत्र सर्वाणि न भवति. सर्वे पुस्तकानि एव. किमर्थम् इत्युक्ते सर्वाणि न भवति. सर्वाणि नपुंसकस्य न आवश्यकं. परन्तु विशेषणपदं. दिस् इस् वेन् यू बहुवारं मया उक्तमासीत्. संस्कृते एतदेव अस्माभिः ज्ञातव्यम्. एकस्य पदस्य विशेषणपदम् अड्जेक्टिव्. This is the adjective for this. Sarvani Atkupwang Sarvani eva bhavitavyam. Atkupwang iti asti. Vani Nakara eva bhavati. Padantapi Nakara eva bhavati. Sarvani eva. सर्वाणि एव. किमर्थम् इत्युक्ते पुस्तकम् इति नपुंसकं. तस्य बहुवचनं पुस्तकानि. तस्य विशेषणपदमपि नपुंसकस्य बहुवचनं भवतु. विशेषणविशेषस्य समानता भवितव्यं. सर्वम् इत्युक्ते लिङ्गस्य विभक्त्याः वचनस्य. All the three must be in agreement. सर्वाणि एव नकार एव. No. Modi. I'll have to see because there is a ikaranta this thing Medhavi like that. Medhavi is asti. I have to see the root of Modi. What does it mean? I have just used simply, but we'll have to check. Modihi va iti drashtavyam. Root drishtva eva vaktavya. सर्वाणि पुस्तकानि we can say सर्वे पुस्तकानि न भवति. तथैव अहं वदन्नस्मि. किमर्थं पुस्तकं नपुंसकं बहुवचनं. तस्मात् तस्य अड्जेक्टिव् अपि
बहुवचनं नपुंसकम् But the way we had सर्वेभ्यो जनेभ्यो. हाँ तत्रापि समानमस्ति किल दट् इस् अकारान्त पुल्लिङ्ग बहुवचन तदपि अकारान्त पुल्लिङ्ग This rule we follow everywhere. If we are using adjective, so it will take the same shape. हाँ सदा सर्वत्र यदा वयं विशेषणपदम् उपयोगं कुर्मः यत्र कुत्रापि यदि विशेषणपदं कुर्मः विशेषणपदं विशेष्यपदस्य समानतया भवितव्यं लिङ्गस्य वचनस्य विभक्त्याः त्रयः अपि समानतया भवितव्यं सर्वाणि एव तत्र अस्तु वयम् अत्र अद्य समापयामः।